नमो गोभ्यः श्रीमतीभ्यः सौरभेयिभ्य एव च नमो ब्रह्मसुताभ्यश्च पवित्राभ्यो नमो नमः। यया सर्वमिदं व्याप्तं जगत्स्थावरजङ्गमं तां धेनुं शिरसा वन्दे भूतभव्यस्य मातरम्। पञ्चगावः समुत्पन्ना मध्यमाने महोदधौ तासां मध्ये तु या नन्दा तस्यै देव्यै नमो नमः। सर्वकामदुघे देवी सर्वतीर्थाभिषेचिनी पावनी सुरभि श्रेष्ठे देवी तुभ्यं नमो नमः। सुरभिस्त्वं जगन्मातर्देवी विष्णुपदे स्थिता सर्वदेवमयी ग्रासं मया दत्तमिमं ग्रस। गवां दृष्ट्वा नमस्कृत्य कुर्याच्चैव प्रदक्षिणं प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा। मातरः सर्वभूतानां गावः सर्वसुखप्रदाः वृद्धिकामाक्षता पुंसां नित्यकार्या प्रदक्षिणा।